परमात्मने स्वाहा कृष्णाय ओम युत आत्मरोति एव सत् आत्मतृप्ति च मानवः आत्मनि एव च सन्तुष्ट तस्य कार्यं न विद्यते ओम तस्य श्री कृष्ण परमात्मने स्वाहा कृष्णाय ओम न एव तस्य क्रीतेन अर्थ न अक्रीतनैः कष्टं न च अस्य सर्वभूतेषु कश्चित् अर्थव्यत्यायश्रयः ओम तस्य श्री कृष्ण परमात्मने स्वाहा कृष्णाय ओम तस्मात् अशक्तः सततं कायं कर्म समाचर अशक्त हि आचरन् कर्म परम आप्नोति पुरुषः ओम तस्य श्री कृष्ण परमात्मने स्वाहा ओम कृष्णाय ओम कर्मणा एव हि संसिद्धिम् आस्तिक्ता जनकादयः लोकसंग्रहम् एभियोऽपि पश्यन् कर्तुमर्हसि ओम तस्य श्री कृष्ण परमात्मने स्वाहा कृष्णाय ओम यत् यत् आचरति श्रेष्ठः तत् एव इतरजनः स यत् प्रमाणं कुरुते लोकतत् अनुवर्तते ओम तस्य श्री कृष्ण परमात्मने स्वाहा कृष्णाय मामे पार्थ अस्ति कर्तव्यं त्रिषु लोकेषु किञ्चन न अवाप्यम् अवाप्तं भवतोरं वर्तते एव च कर्मणि ओम तस्य श्री कृष्ण परमात्मने स्वाहा कृष्णाय ओम यदिहि अहं न वर्तयं जातु कर्माणि अतन्द्रियः माम परत अनुवर्तन्ते मनुष्या परत सर्वशः ओम तस्य श्री कृष्ण परमात्मने स्वाहा कृष्णाय ओम उत्सिदेयो इमे लोका न कुर्यं कर्म चेत् अहं शंकरस्य च करदास्यम् उपहन्यम् इमा प्रजाः ओम तस्य श्री कृष्ण परमात्मने स्वाहा कृष्णाय ओम सक्त कर्माणि अविद्यांशः यथा कुर्वन्ति भारत कुर्याद् विद्यां तथा आसक्तः चीकर्षि लोकसंग्रहम् ओम तस्य श्री कृष्ण परमात्मने स्वाहा कृष्णाय ओम न बुद्धिभेदं जनयेत् अज्ञानं कर्म संगिनं जोषयेत् सर्वकर्माणि विद्यां युक्तो समाचरन् ओम तस्य श्री